बृहस्पते अधियदर्यो अर्हा अद्युमद्विभाति क्रतुमज्जनेषु यद्धीदयच्छवसर्त प्रजात तदस्मा चित्रम् इन्द्रमरुत्व इह पाहि सोमं यथाशा ते अपि वस्सु तव प्रणीति तव शूरशर्मन्नाभिभासन्ति कवयस्य यज्ञाः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विधिमतः सुरुचो वेन स बुध्नि उपमा अस्य विष्टासतश्च योनिमसतश्च विवहा ॐ अधिधेवता प्रत्यधिदेवतासहिताय बृहस्पतये नमः ॐ शृण्वन्ति श्रोणममृतस्य गोपाम् पुण्यामस्य उपशृणो विवाचम् महीं देवीं विष्णुपत्नीमजूर्यां प्रतीची मेनागं हविषायजामः त्रेधा विष्णुदुर्गायो विचक्रमे महीं दिवं पृथिवीमन्तरिक्षं तश्रोणैति श्रव इच्छमान पुण्यग्रश्लोकं यजमानाय कृण्वतीं श्रवणनक्षत्रदेवता विष्णवे नमः ॐ आ क्रतवो यन्तु विश्वता